अन्येषां चैव। अन्येषाञ्चैव देवानाम्। अन्येषां चैव देवानाम्। अन्येषां चैव देवानां। शक्रादीनां शरीरतः। चक्रादीनां शरीरतः। चक्रादीनां शरीरतः। अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः। अन्येषां चैव देवानां शक्रादीनां शरीरतः। अन्येषां चैव देवानां शक्रादीनां शरीरतः। निर्गतं सुमहत्तेजः। निर्गतं सुमहत्तेजः। निर्गतं सुमहत्तेजः। तच्चैक्यं समगच्छत। तच्चैक्यं समगच्छतः। तच्चैक्यं समगच्छत। निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत। निर्गतं सुमहत्तेजस् तच्चैक्यं समगच्छत। निर्गतं सुमहत् तेजस्तच्चैक्यं समगच्छत। निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत। निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत। अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत। अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत। अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत। सुमहत्तेजस्तच्चैक्यं जस्स सुमहत्तेजस्तच्चैक्यं समगच्छत। सुमहत्तेजस्तच्चैक्यं समगच्छत। निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत। अतीव तेजसः कोटम्। अतीव तेजसः कूटम्। अतीव तेजसः कूटम्। ज्वलन्तमिव पर्वतम्। ज्वलन्तमिव पर्वतम्। ज्वलन्तमिव पर्वतम्। अतीव तेजसः कोटं ज्वलन्तमिव पर्वतम्। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम्। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम्। ददृशुस्ते सुरास्तत्र। ददृशुस्ते सुरास्तत्र। ददृशुस्ते सुरास्तत्र। ज्वालाव्याप्तदिगन्तरम्। ज्वाला व्याप्तदिगन्तरम्। ज्वाला व्याप्तदिगन्तरम्। ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम्। ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम्। ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम्। अतीव तेजसः कोटं ज्वलन्तमिव पर्वतम्। ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम्। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम्। ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम्। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम्। ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम्। अतुलं तत्र तत्तेजः। अतुलं तत्र तत्तेजः। अतुलं तत्र तत्तेजः। सर्वदेव शरीरजम्। सर्वदेव शरीरजम्। सर्वदेव शरीरजम्। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्। एकस्थं तदभून्नारी। एकस्थं तदभून्नारी। एकस्थं तदभून्नारी। व्याप्तलोकत्रयं त्विषा। व्याप्तलोकत्रयं त्विषा। व्याप्तलोकत्रयं त्विषा। एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्। एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्। एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। अतुलं तत्र तेजस् अतुलं तत्र अतुलं तत्र तत्तेजः सर्वदेव शरीरजम्। एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। यदभूच्चाम्भवन् तेजः। यदभूच्चाम्भवन् तेजः। यदभूच्च भवन्तेजः तेन जायत तन्मुखम्। तेनाजायत तन्मुखम्। तेनाजायत तन्मुखम्। यदभूच्चाम्भवन्तेजस्तेन जायत तन्मुखम्। यदभूच्च भवन्तेजस्तेनाजायत तन्मुखम्। यदभूच्चाम्भवन्तेजस्तेन जायत तन्मुखम्। यदभूच्चां भवन्तेजस्तेनाजायत तन्मुखम्। यदभूच्च भवन्तेजस्तेनाजायत तन्मुखम्। याम्येन च भवन् केशा। याम्येन च भवन् केशा। याम्येन च भवन् केशा। बाहवो विष्णुतेजसा। बाहवो विष्णुतेजसा। बाहवो विष्णुतेजसा। याम्येन च भवन् केशा बाहवो विष्णुतेजसा। याम्येन च भवन् केशा बाहवो विष्णुतेजसा। याम्येन च भवन् केशा बाहवो विष्णुतेजसा। यदभूच्चां भवन् तेजस्तेन जायत तन्मुखम्। याम्येन च भवन् केशा बाहवो विष्णुतेजसा। यदभूच्चां भवन् तेजस् यदभूच्च भवन् तेजस्तेन तेजस्तेन जायत तन्मुखम्। तेजस्तेन जायत तन्मुखम्। तेजस्तेन जायत तन्मुखम्। यदभूच्चां भवन् तेजस्तेन जायत तन्मुखम्। याम्येन च भवान् केशा बाहवो భవన్ కేశమా, భవాన్ కేశ కాదు. యామ్యేన చ భవన్ యదభూచాం భవన్ తేజస్తేన జాయత తన్ముఖం. యదభూచాం భవన్ తేజస్తేన జాయత తన్ముఖం. యదభూచాం భవన్ తేజస్తేన జాయత తన్ముఖం. Recording in progress. యదభూచాం భవం తేజః. యదభూచాం భవన్ తేజః. యదభూచాం భవన్ తేజః. తేన జాయత తన్ముఖం. తేన జాయత తన్ముఖం. తేన జాయత తన్ముఖం. యదభూచాం భవం తేజస్తేన జాయత తన్ముఖం. యదభూచాం భవన్ తేజస్తేన జాయత తన్ముఖం. యదభూచాం భవన్ తేజస్తేన జాయత తన్ముఖం. యామ్యేన చ భవన్ కేశా. యామ్యేన చ భవన్ కేశా. యామ్యేన చ భవన్ కేశా. బాహవో విష్ణు తేజసా. బాహవో విష్ణు తేజసా. బాహవో విష్ణు తేజసా. యామ్యేన చ భవన్ కేశా బాహవో విష్ణు తేజసా. యామ్యేన చ భవన్ కేశా బాహవో విష్ణు తేజసా. యామ్యేన చ భవన్ కేశా బాహవో విష్ణు తేజసా. యదభూచాం భవన్ తేజస్తేన జాయత తన్ముఖం. యామ్యేన చ భవన్ కేశా బాహవో విష్ణు తేజసా. యదభూచాం భవన్ తేజస్తేన స్తేన జాయత తన్ముఖం. యదభూచాం భవన్ తేజస్తేన జాయత తన్ముఖం. యామ్యేన చ భవన్ కేశా బాహవో విష్ణు తేజసా. యదభూచాం భవన్ తేజస్తేన జాయత తన్ముఖం. యామ్యేన చ భవన్ కేశా బాహవో విష్ణు తేజసా. సౌమ్యేన స్తనయోర్యుగ్మం. సౌమ్యేన స్తనయోర్యుగ్మం. సౌమ్యేన స్తనయోర్యుగ్మం. మధ్యం చైంద్రేణ చాభవత్. మధ్యం చైంద్రేణ చాభవత్. మధ్యం చైంద్రేణ చాభవత్. సౌమ్యేన స్తనయోర్యుగ్మం మధ్యం చైంద్రేణ చాభవత్. సౌమ్యేన స్తనయోర్యుగ్మం మధ్యం చైంద్రేణ చాభవత్. సౌమ్యేన స్తనయోర్యుగ్మం మధ్యం చైంద్రేణ చాభవత్. వారుణేన చ జంఘోరు. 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 నితంబస్తేజసా భువః. నితంబస్తేజసా భువః. నితంబస్తేజసా భువః. వారుణేన చ జంఘోరు నితంబస్తేజసా భువః. वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः। वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः। సౌమ్యేన స్తనయోర్యుగ్మం మధ్యం చైంద్రేణ చాభవత్ వారుణేన చ జంఘోరు నితంబస్తేజసా భువః. सौम्येन स्तनयोर्युग्मं मद्यं चेन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः। सौम्येन स्तनयोर्युग्मं मध्यं चेन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः। బ్రహ్మణస్తేజసా పాదౌ. ब्रह्मणस्तेजसा पादौ। ब्रह्मणस्तेजसा पादौ। తదంగుల్యోర్కతేజసా. तदं गुल्योर्कतेजसा। तदं गुल्योर्कतेजसा। బ్రహ్మణస్తేజసా పాదౌ తదంగుల్యోర్కతేజసా. ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा। ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा। వసూనాం చ కరాంగుల్యః. वसूनां च कराङ्गुल्यः। वसूनां च कराङ्गुल्यः। కౌబేరేణ చ నాసికా. कौबेरेण च नासिका। कौबेरेण च नासिका। వసూనాం చ కరాంగుల్యః కౌబేరేణ చ నాసికా. वसूनां च कराङ्गुल्यः कौबेरेण च नासिका। वसूनां च कराङ्गुल्यः कौबेरेण च नासिका। బ్రహ్మణస్తేజసా పాదౌ తదంగుల్యోర్కతేజసా వసూనాం చ కరాంగుల్యః కౌబేరేణ చ నాసికా. ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका। ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका। తస్యాస్తు దంతాः సంభూతాः. तस्यास्तु दन्ताः सम्भूताः। तस्यास्तु दन्ताः सम्भूताः। ప్రాజాపత్యేన తేజసా. प्राजापत्येन तेजसा। प्राजापत्येन तेजसा। తస్యాస్తు దంతాः సంభూతాः ప్రాజాప్రత్యేన తేజసా. తస్యాస్తు దంతాः సంభూతాः ప్రాజాపత్యేన తేజసా. వస్తే కదా గురువు. తస్యాస్తు దంతాः సంభూతాः ప్రాజాపత్యేన తేజసా. तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा। तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन स तेजसा। నయనత్రితయం జిజ్ఞే. नयनत्रितयं जज्ञे। नयनत्रितयं जज्ञे। తథా పావక తేజసా. तथा पावक तेजसा। तथा पावक तेजसा। నయనత్రితయం జిజ్ఞే తథా పావక తేజసా. नयनत्रितयं जज्ञे तथा पावक तेजसा। नयनत्रितयं जज्ञे तथा पावक तेजसा। తస్యాస్తు దంతాः సంభూతాः ప్రాజాపత్యేన తేజసా నయనత్రితయం జిజ్ఞే తథా పావక తేజసా. तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावक तेजसा। तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावक तेजसा। భ్రువౌ చ సంధ్యయోస్తేజః. भ्रुवौ च सन्ध्य భ్రువౌ చ సంధ్యయోస్తేజః. भ्रुवौ च सन्ध्ययोस्तेजः। भ्रुवौ च सन्ध्ययोस्तेजः। भ्रुवौ च सन्ध्ययोस्तेजः। శ్రవణావనిలస్య చ. श्रवणावनिलस्य च। श्रवणावनिलस्य च। భ్రువౌ చ సంధ్యయోస్తేజः శ్రవణావనిలస్య చ. भ्रुवौ च सन्ध्ययस्तेजः। भ्रुवौ च सन्ध्ययोस्तेजः श्रवण వనిలస్య చ. भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च। भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च। అన్యేషాం చైవ దేవానాం. अन्येषां चैव देवानां। अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। सम्भवस्तेजसां शिव, सम्भवस्तेजसां शिवा। अन्येषां चैव देवानां सम्भवस्ते जसां शिवा। अन्येषां चैव देवानां सम्भवस्तेजसां शिवा, अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। भ्रू च सन्ध्ययोस्तेजस्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य ते अन्येषां श्रवणावनिलस्य च। भ्रुवौ च सन्ध्ययोस्तेजश्रवणाव भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च। भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च, भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिव। ततः समस्तदेवानां ततः समस्तदेवानां तेजो राशिसमुद्भवाम् तेजो राशिसमुद्भवां, तेजो राशिसमुद्भवां। ततः समस्तदेवानां तेजो राशिसमुद्भवाम् ततः समस्तदेवानां तेजो राशिसमुद्भवां, ततः समस्तदेवानां तेजो राशिसमुद्भवां। तां विलोक्य मुदं ताौ विलोक्य मुदं प्रापुरमरामहिषार्दिताः। प्रापुरमरामहिषार्दिता, प्रापुरमरामहिषार्दिता। ताः। प्रापुरमरामहिषार्दिताः। तां विलोक्य मुदं प्रापुरमरामहिषार्दिताः। ताौ विलोक्य मुदं प्रापुरमरामहिषार्दिताः, ताौ विलोक्य मुदं प्रापुरमरामहिषार्दिताः। ततः समस्तदेवानां तेजो राशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरामहिषार्दिताः। ततः समस्तदेवानां तेजो राशिसमुद्भवां ताौ विलोक्य मुदां प्रापुरमरामहिषार्दिताः। ముదాం కాదు, ముదం. ततः समस्तदेवानां तेजो राशिसमुद्भवां ताौ विलोक्य मुदं प्रापुरमरामहिषार्दिताः। ततः समस्तदेवानां तेजो राशिसमुद्भवां ताौ विलोक्य मुदं प्रापुरमरामहिषार्दिताः। శూలం శూలాద్ వినిష్కృష్య शूलं शूलाद्विनिष्कृष्य, शूलं शूलाद्विनिष्कृष्य। దదౌ తస్యేపి నాకధిక ददौ तस्यै पिनाकिदधृक् పినాకధృక पिनाकधृक्, ददौ तस्यै पिनाकधृक्। శూలం శూలాద్ వినిష్కృష్య దదౌ తస్యేపి నాకధృక शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक्, शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक्। చక్రం చ దత్తవాన్ కృష్ణః चक्रं च दत्तवान् कृष्णः, चक्रं च दत्तवान् कृष्णः। సముత్పాద్య స్వచక్రతః समुत्पाद्य स्वचक्रतः, समुत्पाद्य स्वचक्रतः। చక్రం చ దత్తవాన్ కృష్ణः సముత్పాద్య స్వచక్రతః चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः, चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः। శూలం శూలాద్ వినిష్కృష్య దదౌ తస్యై పినాకధృక చక్రం చ దత్తవాన్ కృష్ణः సముత్పాద్య స్వచక్రతః। शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः। शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक्। चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः। Recording in progress. శంఖం చ వరుణశక్తిం. शङ्खं च वरुणशक्तिम्, शङ्खं च वरुणशक्तिम्। దదౌ తస్యే హుతాశనః. ददौ तस्यै हुताशनः, ददौ तस्यै हुताशनः। Recording in progress. శంఖం చ వరుణశక్తిం. शङ्खं च वरुणशक्तिम्, शङ्खं च वरुणशक्तिम्। దదౌ తస్యే హుతాశనః. ददौ तस्यै हुताशनः, ददौ तस्यै हुताशनः। శంఖం చ వరుణశక్తిం దదౌ తస్యే హుతాశనః. शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः, शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः। మారుతో దత్తవాంశ్చాపం. मारुतो दत्तवांश्चापम्, मारुतो दत्तवांश्चापम्। బాణపూర్ణే తథేషు ధీ. बाणपूर्णे तथेषु धी, बाणपूर्णे तथेषु धी। మారుతో దత్తవాంశ్చాపం బాణపూర్ణే తథేషు ధీ. मारुतो दत्तवांश्चापं बाणपूर्णे तथेषु धी, मारुतो दत्तवांश्चापं बाणपूर्णे तथेषु धी। శంఖం చ వరుణశక్తిం దదౌ తస్యే హుతాశనః మారుతో దత్తవాంశ్చాపం బాణపూర్ణే తథేషు ధీ. शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषु धी, शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषु धी। వజ్రమింద సముత్పాద్య. वज्रमिन्दः समुत्पाद्य, वज्रमिन्दः समुत्पाद्य। కులిశాదమరాధిపః, కులిశాదమరాధిపః. कुलिशादमराधिपः, कुलिशादमराधिपः। వజ్రమింద సముత్పాద్య కులిశాదమరాధిపః. वज्रमिन्दः समुत्पाद्य कुलिशादमराधिपः, वज्रमिन्दः समुत्पाद्य कुलिशादमराधिपः। దదౌ తస్యే సహస్రాక్షో. ददौ तस्यै सहस्राक्षो, ददौ तस्यै सहस्राक्षो। ఘంటామైరావతాద్గజాత్. ऐरावताद्गजात्, घण्टामैरावताद्गजात्। దదౌ తస్యే సహస్రాక్షో ఘంటామైరావతాద్గజాత్. ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात्, ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात्। వజ్రమింద సముత్పాద్య కులిశాదమరాధిపః తదౌ తస్యే సహస్రాక్షో ఘంటామైరావతాద్గజాత్. वज्रमिन्दः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात्, वज्रमिन्दः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात्। కాలదండాద్యమోదండం. कालदण्डाद्यमोदण्डम्, कालदण्डाद्यमोदण्डम्। పాశం చాంబుపతిర్దదౌ. पाशं चाम्बुपतिर्ददौ, पाशं चाम्बुपतिर्ददौ। కాలదండాద్యమోదండం పాశం చాంబుపతిర్దదౌ. कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ, कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ। ప్రజాపతిశ్చాక్షమాలాం. प्रजापतिश्चाक्षमालां, प्रजापतिश्चाक्षमालां। దదౌ బ్రహ్మా కమండలం. ददौ ब्रह्मा कमण्डलं, ददौ ब्रह्म కమండలుం. ददौ ब्रह्मा कमण्डलुं, ददौ ब्रह्मा कमण्डलुम्। ప్రజాపతిశ్చాక్షమాలాం దదౌ బ్రహ్మా కమండలం. प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुं, प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम्। కాలదండాద్యమోదండం పాశం చాంబుపతిర్దదౌ ప్రజాపతిశ్చాక్షమాలాం దదౌ బ్రహ్మా కమండలం. कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम्, कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम्। कालदण्डाद्यमो दण्डं पाशञ्चाम्बुपतिर्ददौ ప్రజాపతిశ్చాక్షమాలాం దదౌ బ్రహ్మా కమండలుం. సమస్తరు కాలదండ చాలమ్మా. సమస్తరోమకూపేషు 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 నిజరశ్మీన్ దివాకరః నిజరశ్మీన్ దివాకరः నిజరశ్మీన్ దివాకరः సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరః సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరः సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరः కూపేషు దీర్ఘం లేదు. కూపేషు సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరః సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరः సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరः కాలస్య దత్తవాన్ ఖడ్గం కాలశ్చ దత్తవాన్ ఖడ్గం కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం తస్యాశ్చర్మ నిర్మలం తస్యాశ్చర్మ చ నిర్మలం కాలస్య దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరః కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరः కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం సమస్తరోమకూపేషు సమంతాక్షరం నిజరశ్మీన్ పెట్టండి. సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరః కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరः కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ నిర్మల తస్యాశ్చర్మ చ నిర్మలం మళ్ళీ సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరः కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం సమస్తరోమకూపేషు నిజరశ్మీన్ దివాకరः కాలశ్చ దత్తవాన్ ఖడ్గం తస్యాశ్చర్మ చ నిర్మలం క్షీరోదశ్చామలం హారం క్షీరోదశ్చామలంహారం క్షీరోదశ్చామలంహారం అజరే చ తథాంబరే అజరే చ తథాంబరే అజరే చ తథాంబరే క్షీరోదశ్చామలం హారమజరే చ తథాంబరే క్షీరోదశ్చామలంహార మజరే మజరే చ తథాంబరే క్షీరోదశ్చామలంహార మజరే చ తథాంబరే క్షీరోదశ్చామలంహార మజరే చ తథాంబరే చూడామణిం తథా దివ్యం చూడామణిం తథా దివ్యం చూడామణిం తథా దివ్యం కుండలే కటకాని చ కుండలే కటకాని చ కుండలే కటకాని చ చూడామణిం తథా దివ్యం కుండలే కటకాని చ చూడామణిం తథా దివ్యం కుండలే కటకాని చ చూడామణిం తథా దివ్యం కుండలే కటకాని చ క్షీరదశ్చామలం హారమజరే చ తథాంబరే చూడామణిం తథా దివ్యం కుండలే కటకాని చ క్షీరోదశ్చామలం హారమజరే చ తథాంబరే చూడామణిం తథా దివ్యం కుండలే కటకాని చ క్షీరోదశ్చామలం హార మజరే చ తథాంబరే చూడామణిం తథా దివ్యం కుండలే కటకాని చ అర్ధచంద్రం తథా శుభ్రం అర్ధచంద్రం తథా శుభ్రం అర్ధచంద్రం తథా శుభ్రం కేయూరాన్ సర్వబాహుషు కేయూరాన్ సర్వబాహుషు కేయూరాన్ సర్వబాహుషు అర్ధచంద్రం తథా శుభ్రం కేయూరాన్ సర్వబాహుషు అర్ధచంద్రం తథా శుభ్రం కేయూరాన్ సర్వబాహుషు అర్ధచంద్రం తథా శుభ్రం కేయూరాన్ సర్వబాహుషు నూపురౌ విమలౌ తద్వద్ నూపురౌ విమలౌ తద్వద్ నూపురౌ విమలౌ తద్వద్ గ్రైవేయకమనుత్తమం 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 నూపురౌ విమలౌ తద్వద్ గ్రైవేయకమనుత్తమం నూపురౌ విమలౌ తద్వద్గ్రైవేయకమనుత్తమం నూపురౌ విమలౌ తద్వద్గ్రైవేయకమనుత్తమం అర్ధచంద్రం తథా శుభ్రం కేయూరాన్ సర్వబాహుషు నూపురౌ విమలౌ తద్వద్ గ్రైవేయకమనుత్తమం అర్ధచంద్రం తథా శుభ్రం కేయూరాన్ సర్వబాహుషు నూపురౌ విమలౌ తద్వద్గ్రైవేయకమనుత్తమం. अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम्। అంగుళీయకరత్నాని. అంగుళీయకరత్నాని అంగుళీయకరత్నాని. సమస్తాస్వంగులీషు చ. సమస్తాస్వంగులీషు చ సమస్తాస్వంగులీషు చ. అంగుళీయకరత్నాని సమస్తాస్వంగులీషు చ. అంగుళీయకరత్నాని సమస్తాస్వంగులీషు చ అంగుళీయకరత్నాని సమస్తాస్వంగులీషు చ. విశ్వకర్మా దదౌ తస్యై. విశ్వకర్మా దదౌ తస్యై విశ్వకర్మా దదౌ తస్యై. పరశించాతి నిర్మలం. పరశించాతి నిర్మలం పరశించాతి నిర్మలం. విశ్వకర్మా దదౌ తస్యై పరశించాతి నిర్మలం. విశ్వకర్మా దదౌ తస్యై పరశించాతి నిర్మలం విశ్వకర్మా దదౌ తస్యై పరశించాతి నిర్మలం. అంగుళీయకరత్నాని సమస్తాస్వంగులీషు చ విశ్వకర్మా దదౌ తస్యై పరశించాతి నిర్మలం. అంగుళీయకరత్నాని సమస్తాస్వంగులీషు చ విశ్వకర్మా దదౌ తస్యై పరిశించాతి నిర్మలం. అంగుళీయకరత్నాని సమస్తాస్వంగులీషు చ విశ్వకర్మా దదౌ తస్యై పరిశించాతి నిర్మలం. అస్త్రాణ్యనేక రూపాణి. అస్త్రాణ్యనేక రూపాణి అస్త్రాణ్యనేక రూపాణి. తథా భేద్యం చ దంశనం. తథాభ్యేద్యం చ దంశనం తథాభ్యేద్యం చ దంశనం. అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం. అస్త్రాణ్యనేక రూపాణి అస్త్రాణ్యనేక తథా భేద్యం చ దంశనం. అస్త్రాణ్యనేక రూపాణి తథాభేద్యం చ దంశనం అస్త్రాణ్యనేక రూపాణి తథాభేద్యం చ దంశనం. అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం. అస్త్రాణ్యనేక రూపాణి తథాభేద్యం చ దంశనం అస్త్రాణ్యనేక రూపాణి తథాభేద్యం చ దంశనం. అమ్లాన పంకజామాలాం. అమ్లాన పంకజాం మాలా. మాలాం. అమ్లాన మాలా అమ్లాన పంకజాం మాలాం. శిరస్సురచి చాపరాం. శిరస్యురసి చాపరాం శిరస్యురసి చాపరాం. అమ్లాన పంకజాం మాలాం శిరస్సురసి చాపరాం. అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం. శిరస్సురసి చాపరాం శిరస్సు రసి చాపరాం అమ్లాన పంకజాం మాలాం శిరస్సురసి చాపరాం. అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం. అస్త్రాణ్యనేక రూపాన్ని తథా భేద్యం చ దంశనం అమ్లాన పంకజాం మాలాం శిరస్సురసి చాపరాం. అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం దంశనం. దంశనం దంశనం. అస్త్రాణ్యనేక రూపాన్ని తథా భేద్యం చ దంశనం. అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం. అమ్లాన పంకజాం మాలాం. అమ్లాన పంకజాం మాలాం అమ్లాన పంకజాం మాలాం. శిరస్సురసి చాపరాం. శిరస్యురసి చాపరాం శిరస్యురసి చాపరాం. అమ్లాన పంకజాం మాలాం శిరస్సురసి చాపరాం. అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం. అస్త్రాణ్యనేక రూపాన్ని తథా భేద్యం చ దంశనం అమ్లాన పంకజాం మాలాం శిరస్సురసి చాపరాం. అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం ఆమ్లాన పంకజాం మాలాం. అమ్లాన కాదు, అమ్లాన. అమ్లాన అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం. అస్త్రాణ్యనేక రూపాన్ని తథా భేద్యం చ దంశనం అమ్లాన పంకజాం మాలాం శిరస్సురసి చాపరాం. చాలు. అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం అస్త్రాణ్యనేక రూపాణి తథా భేద్యం చ దంశనం అమ్లాన పంకజాం మాలాం శిరస్యురసి చాపరాం. Recording. Recording in progress. अददज्जलधिस्तस्यै। अददज्जलधिस्तस्यै अददज्जलधिस्तस्यै। पङ्कजञ्चातिशोभनम्। पङ्कजञ्चातिशोभनम् पङ्कजञ्चातिशोभनम्। हिमवान् वाहनं सिंहम्। हिमवान् वाहनं सिंहम् हिमवान् वाहनं सिंहम्। रत्नानि विविधानि च। रत्नानि विविधानि च रत्नानि विविधानि च। हिमवान् वाहनं सिंहं रत्नानि विविधानि च। हिमवान् वाहनं सिंहं रत्नानि विविधानि च। हिमवान् वाहनं सिंहं रत्नानि विविधानि च। अददज्जलधिस्तस्यै पङ्कजञ्चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च। अददज्जलधिस्तस्यै पङ्कजञ्च। अददज्जलधिस्तस्यै अददज्जलधिस्तस्यै। अददज्जलधिस्थस्यै पङ्कजञ्चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च। अददज्जलधिस्थस्यै पङ्कजञ्चातिशोभिनम् हिमवान् वाहनं सिंहं शोभनम्। शोभनम्। अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च। अददज्जलधिस्थस्यै पङ्कजञ्चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च। अददज्जलधिस्थस्यै पङ्कजञ्चा। अददज्जलधिस्तस्यै अददज्जलधिस्तस्यै। अददज्जलधिस्थस्यै पङ्कजञ्चातिशोभिनम् शोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च। अददज्जलधिस्थस्यै पङ्कजञ्चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च। गुड्। अददज्जलधिस्तस्यै पङ्कजञ्चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च। नेक्स्ट्। ददावशून्यं श्रुरया। ददावशून्यं सुरया ददावशून्यं सुरया। पानपात्रं धनाधिपः। पानपात्रं धनाधिपः पानपात्रं धनाधिपः। ददावशून्यं सुरया पानपात्रं धनाधिपः। ददावशून्यं सुरया पानपात्रं धनदाधिपः। धनाधिपः। ददावशून्यं सुरया पानपात्रं धनाधिपः। ददावशून्यं सुरया पानपात्रं धनाधिपः। शेषस्य सर्वनागेशो। शेषश्च सर्वनागेशो शेषश्च सर्वनागेशो। महामणिविभूषितम्। मणिविभूषितं महामणिविभूषितम्। शेषस्य सर्वनागेशो महामणिविभूषितम्। शेषश्च सर्वनागेशो महामणिविभूषितम्। शेषश्च सर्वनागेशो महामणिविभूषितम्। ददावशून्यं सुरया पानपात्रं धनाधिपः। शेषस्य सर्वनागेशो महामणिविभूषितम्। ददावशून्यं सुरया पानपात्रं धनाधिपः। शेषश्च सर्वनागेशो महामणिविभूषितम्। ददावशून्यं सुरया पानपात्रं धनाधिपः। शेषश्च सर्वनागेशो महामणिविभूषितम्। नागहारं ददौ तस्यै। नागहारं ददौ तस्यै नागहारं ददौ तस्यै। धत्ते यः पृथिवीमिमाम्। धत्ते यः पृथिवीमिमां धत्ते यः पृथिवीमिमां। नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम्। नागहारं ददौ तस्यै धत्ते यः पृथ्वीमिमां। नागहारं ददौ तस्यै धत्ते यः पृथ्वीमिमाम्। अन्यैरपि सुरैर्देवी। अन्यैरपि सुरैर्देवी अन्यैरपि सुरैर्देवी। भूषणैरायुधैस्तथा। भूषणैरायुधैस्तदा भूषणैरायुधैस्तदा। भूषणैरायुधैस्तथा। भूषणैरायुधैस्तथा भूषणैरायुधैस्तथा। Recording in progress. अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छताम्। अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छता। अतीव तेजसः कोटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम्। अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषा। यदभूच्चाम्भवन् तेजस्तेना जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा। सौम्येन स्तनयोर्युग्मं मध्यं चैन्देन चाभवत् वारुणेन च जङ्घोरूणितं वस्तेजसा भुवः। ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका। तस्यास्तदन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयञ्जज्ञे तथा पावकतेजसा। भ्रू च सन्धयोस्तेजःश्रवणावनिलस्य च अन्येषाञ्चैव देवानां सम्भवस्तेजसां शिवा। ततः समस्तदेवानां तेजो राशिसमुद्भवा तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः। शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः। शङ्खं च वरुणशक्तं ददौ तस्यै हुताशनः। मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधे। वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावतात् गजात्। कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुम्। समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालस्य दत्तवान् खड्गं तस्याश्चर्म च निर्मलं। क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च। अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम्। अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम्। अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशिञ्चाति निर्मलम्। अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम्। हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपातं धनाधिपः। शेषस्य सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्तेय पृथिवीमिमाम्। अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिदानाद्योच्चैः साट्टहासं मुहुर्मुहुः। तस्यानादेन घोरेण कृत्स्नमापूरितन्नभा अमायतातिमहता प्रतिशब्दो महानभूत्। चुक्षुभुः सकला लोकाः समुद्राश्च चकम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः। जयेति देवास्य मुदा तामोच सिंहवाहिनी। तुष्टुवुर्मुनयस्यैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं तैलोक्यमरारयः। सन्नद्धा किल सैन्यास्ते समुत्तस्थुरुदायुधाः। आह किमेतद्धि क्रोधादाभाष्यमहिषासुरः। अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः। तदर्श ततो देवीं व्याप्तलोकत्रयान्त्विषां पादाक्रान्त्यानन्दभुवं किरीटो लिखिताम्बरां क्षोभिताशेषपातालां धनुज्जानिस्वनेन ताम्। दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवृत्ते युद्धं तया देव्या सुरद्विषां। शस्त्रास्त्रै बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः। ॐ।